स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुद्विषां बलयिता सतैर्विद्युताम् कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरे काव्यलक्षणस्य यत् अधिकरणं वर्तते तत्र पंडितराजेन स्वसम्मतं काव्यलक्षणं कृतं। रमणीयार्थप्रतिपादक शब्दः काव्यम् इति यत् काव्यलक्षणं वर्तते तत्र रमणीय पदार्थः कः इति विचारितं। रमणीय पदार्थे परिष्कृते काव्यस्य किं स्वरूपं स्थिरं भवति इति निरूपयितुं परिष्कारत्रयं कृतं। तत्र प्रथमः परिष्कारः, द्वितीयः परिष्कारः, तृतीयः परिष्कारश्च। एतेषां परिष्काराणां तात्पर्यं पूर्वं प्रतिपादितं। तत्र तृतीयः परिष्कारः आसीत् स्वविशिष्टजनकतावच्छेदकार्थ प्रतिपादकता संसर्गेण चमत्कारत्ववच्छब्दत्वं काव्यत्वम्। चमत्कारत्ववान् शब्दः काव्यम्। तत्र शब्दे चमत्कारत्ववत्वं केन संबंधेन वर्तते स संबंधः उक्तः स्वविशिष्ट जनकतावच्छेदकार्थ प्रतिपादकता रूपः स संबंधः अस्ति। अत्र स्वशब्देन चमत्कारत्वं गृहीतं, तेन विशिष्टः चमत्कारः भवति। अतः चमत्कारस्य जनकता या भावनायां भवति तत्र विषयिता संबंधेन वर्तमानः चमत्कार जनकतायाः अवच्छेदकः जा अर्थः तस्य प्रतिपादकता बोधकता संबंधः वर्तते। एवमपि पूर्वं प्रतिपादितं यत् अस्मिन् तृतीये परिष्कारे स्वशब्देन यदि चमत्कारत्वं गृह्यते तर्हि लक्षणं पर्यवसन्नं भवति चमत्कारत्ववान् शब्दः काव्यम्। किन्तु एतादृशः व्यवहारः न भवति। चमत्कारवान् शब्दः काव्यम् उच्यते, चमत्कारवत् काव्यं भवति। काव्यशब्दबोध्यं चमत्कारवत् भवति, न तु चमत्कारत्ववत्। चमत्कारत्ववत् काव्यम् इति व्यवहारः नास्ति। अतः तादृशः परंपरा संबंधः व्यवहारेण प्रामाणिकः नास्ति। अतः रसगंगाधरस्य रसचंद्रिका कृता उक्तं यत् स्वशब्देन चमत्कारत्वं न ग्राह्यम् अपितु चमत्कारः एव ग्राह्यः। तेन स्वशब्देन चमत्कारः ग्राह्यः, तो चमत्कारेण विशिष्टा जा वर्तते जनकता। तो चमत्कारेण विशिष्टा अस्ति जनकता। अत्र जनकतायां वैशिष्ट्यं किं वर्तते?
चमत्कारः जन्यः वर्तते, तेन निष्ठा या वर्तते जन्यता, तेन निरूपिता जनकता भावनायां वर्तते। एवं चमत्कारः स्वनिरूपितत्व संबंधेन जनकतया संबद्धः भवति। तर्हि स्वेन चमत्कारेण विशिष्टा स्वनिष्ठजन्यता निरूपित जनकतावत्वेन संबद्धा, स्वनिष्ठजन्यता निरूपितत्वेन स्वः चमत्कारः तस्मिन् वर्तते जन्यता, तया निरूपितत्वं जनकतायाम् अस्ति। तस्वेन चमत्कारेण विशिष्टा स्वनिष्ठजन्यता निरूपितत्व संबंधेन संबद्धा या वर्तते जनकता, तस्याः विषयिता संबंधेन अवच्छेदकः यः वर्तते अर्थः, तस्य प्रतिपादकः शब्दः काव्यम् इति उक्तम्। एतेन काव्यलक्षणम् अति लघु भवति। चमत्कारवान् शब्दः काव्यम्, चमत्कारवान् शब्दः काव्यम्, अथवा चमत्कारजनक भावना विषयार्थ बोधकः शब्दः काव्यम्। यह शब्दः तम अर्थं बोधयति यस्य अर्थस्य भावनया चमत्कारः भवति, लोकोत्तरः आह्लादः भवति। इत्थं पंडितराज निरूपित काव्य लक्षणस्य निष्कर्षः जातः चमत्कारजनक भावना विषयार्थ बोधकः शब्दः काव्यम्, चमत्कारवान् शब्दः काव्यम् इति। शब्दे चमत्कारवत्वं च चमत्कारजनकतावच्छेदकार्थ प्रतिपादकत्व संबंधेन गृह्यते। एतत् पूर्वम् उक्तं स्वसम्मतं काव्यलक्षणं पंडितराजेन प्रत्यपादि। अद्य अग्रिमः ग्रन्थः विचारणीयः वर्तते, यत्र प्राचां मम्मटादीनां यत् काव्यस्वरूपम् अस्ति तस्य निराकरणम् अस्ति। एवं काव्यलक्षणाधिकरणे प्राचां काव्यलक्षणस्य खण्डनं निराशः विषयः वर्तते। अत्र प्राचीनाः ये सन्ति ते काव्यलक्षणे शब्दार्थयोः द्वन्द्वसमासे निवेशं कुर्वन्ति। तेन शब्दार्थो काव्यम् इति वदन्ति। भामः शब्दार्थौ सहितौ काव्यम् इति उक्तवान्। तत्र सहित शब्देन
द्वादश संबंधाः उक्ताः इति श्रृंगार प्रकाशे स्पष्टम्। तत्र साहित्य शास्त्रीयाः चत्वारः सिद्धांत संबंधाः अर्थात चत्वारि साहित्यानि सन्ति। दोषहानम, गुणोपादानम, अलंकार योगः और रसाभियोगश्च। तेन श्रृंगार प्रकाश मतेन सिद्ध्यति यत् अदोषौ शगुनौ सालंकारौ कारौ सरसौ शब्दार्थौ काव्यम्। पुनः सरस्वती कंठाभरणे संक्षिप्य उक्तं वर्तते अदोषं गुणवत् काव्यम् अलंकारैरलंकृतं रसान्वितं कविः कुर्वन् कीर्तिं प्रीतिं च विन्दति। ध्वन्यालोकेऽपि यत्र तत्र वृत्तौ शब्दार्थयोः एव काव्यत्वं स्वीकृतम्। चमत्कारिणौ शब्दार्थौ काव्यम् लोकोत्तराह्लादजनकौ शब्दार्थौ काव्यम्। मम्मटेन तददोषौ शब्दार्थौ सगुणौ अनलंकृति पुनः क्वापि इति स्वरूपं बोधितम्। इदं लक्षणवाक्यम् अस्ति अथवा नास्ति इति तु अन्यत् वर्तते, किन्तु शब्दार्थौ तत् इति उक्तम्। शब्दार्थौ तत्शब्देन काव्यम्। तो कीदृशौ शब्दार्थौ तो अदोषौ सगुणौ क्वापि यत्र रसः स्फुटः न भवति तत्र तो अलंकारस्य अपेक्षा भवति, किन्तु यत्र रसः स्फुटः तत्र अनलंकृति अपि शब्दार्थौ काव्यम्। न अलंकृति ययोः तौ शब्दार्थौ काव्यम्। तत्र वृत्तौ प्रतिपादितं यत् अदोषौ सगुणौ सर्वत्र सालंकारौ क्वचित् स्फुटालंकारौ अपि शब्दार्थौ काव्यम्। एवं प्राचां काव्यस्वरूप प्रतिपादने शब्दार्थयोः समानत्वेन निवेशः वर्तते। द्वंद्व समासे प्राधान्येन निवेशः अस्ति, विशेष्यत्वेन निवेशः वर्तते। किन्तु पंडितराजेन यत् लक्षणं कृतं तत्र यद्यपि अर्थस्यापि निवेशः अस्ति, शब्दस्यापि निवेशः वर्तते, किन्तु तत्र अर्थः शब्दे प्रतिपादकत्वेन विशेषणं वर्तते। शब्दः एव विशेष्यः अस्ति। अत्र तु शब्दार्थौ इति उभौ विशेष्यत्वेन निवेशितौ। शब्दार्थयोः विशेषत्वेन विशेषणत्वेन दोषाभावः अलंकार सद्भावः गुणसद्भावश्च निवेशितः अस्ति। तो प्राचां
काव्यस्वरूपं वर्तते तस्य निष्कर्षम् आदाय पंडितराजः अग्रे वदति यत् यत्तु प्राञ्चः यत् प्राञ्चः प्राचीनाः मम्मटादयः किन्तु यत् इति याहुः इति एवं कथयन्ति। किं कथयन्ति? अदोषौ सगुणौ सालंकारो शब्दार्थो काव्यम् इति यदाहुः। प्राग्भिः प्राचीनैः किमुक्तं? दोषरहितौ गुणसहितौ सालंकारो अलंकार सहितौ शब्दार्थौ काव्यपदेन बोध्यौ। काव्य पदस्य प्रवृत्ति निमित्तं वर्तते दोषाभावालंकार गुण सहित शब्दार्थ युगलत्वम्। त इति प्राञ्चः या आहुः वदन्ति तत्र विचार्यते। तत्र तद्विषये प्राचां काव्यविषयकम् एतद् यत् वचनं वर्तते तस्य विषये विचार्यते। तत्र पूर्वं शब्दार्थो इति विशेष्य पदार्थो यो अस्तः विशेष्य दलं यत् वर्तते तस्य विषये विचारः क्रियते। तर्हि कथयति प्राचीनैः शब्दार्थो इत्यत्र द्विवचनेन काव्यम् इति एकवचनेन सूचितं किम्? कि न केवलः शब्दः काव्यम् न केवलः अर्थः काव्यम् अपितु उभौ काव्यम्। काव्यत्वं शब्दार्थ युगले वर्तते। अतएव उच्यते शब्दार्थ युगलम् न काव्य शब्द वाच्यम्। काव्य शब्दः वर्तते तेन वाच्यम् अभिधया बोध्यम् शब्दार्थ युगलम् नास्ति। काव्य शब्दस्य संकेतग्रहा काव्यपदस्य शक्तिः शब्दार्थ युगले अस्ति इत्यत्र किमपि प्रमाणं नास्ति। मानाभावात् मान शब्दस्य अर्थः वर्तते प्रमाणम्। तब मानस्य प्रमाणस्य अभावात् शब्दस्य कस्यचित् शब्दस्य कस्मिन् अर्थे संकेतः वर्तते इत्यत्र प्रमाणं वर्तते। वयं प्रमाणेन जानीमः यत् अस्य शब्दस्य अयम् अर्थः, अस्य शब्दस्य अस्मिन् अर्थे संकेतः अस्ति, शक्तिः अस्ति। तानि प्रमाणानि गणितानि सन्ति कि व्याकरणेन कोशेन आप्तवाक्येन विवृत्या प्रसिद्धपदस्य सान्निध्येन
व्यवहारात् वाक्यशेषाच्च वयं शब्दस्य अर्थं निर्णयामः। शक्तिग्रहं व्याकरणोपमान पुरुषाप्तवाक्य वाक्याद् व्यवहारतश्च वाक्यस्य शेषाद् विवृतेः वदन्ति सानिध्यतः सिद्धपदस्य वृद्धा। अत्र शक्तिग्राहकेषु व्याकरणादिषु एकमपि प्रमाणं नास्ति येन काव्यशब्दस्य शब्दार्थयुगले शक्तिः बोध्यते कि काव्यशब्दस्य अर्थः वर्तते शब्दार्थयुगलम् इति। तन्मानाभावात् तर्हि प्रश्नः भवति रमणीयार्थ प्रतिपादक शब्दः शब्द विशेषः भवता काव्य पदार्थः उक्तः। शब्द विशेषः काव्य पदार्थः अस्ति, तत्र किं प्रमाणं वर्तते भवता? तर्हि कथयति शब्द विशेषस्य काव्य पदार्थत्वे व्यवहारः प्रमाणं वर्तते। शक्तिग्राहकेषु शिरोमणिः व्यवहारः वर्तते। कश्चिदपि बालः व्यवहारेणैव प्रवृत्ति निवृत्ति रूप व्यवहारेणैव कस्यचित् शब्दस्य अर्थं जानाति, कस्यचित् शब्दस्य शक्तिम् अर्थविशेषे निर्णयति। तो शक्ति ग्राहकः यः वर्तते व्यवहारः स बोधयति यत् शब्द विशेषः एव काव्य पदार्थः। तत्र व्यवहारः वर्तते काव्यम् उच्चैः पठ्यते। तो काव्यम उच्चस्वरेण पठ्यते, तो पठन क्रियाया कर्मत्वं शब्द विशेषे एव संभवति। यतो हि उच्चारणं व्यक्त वचनम पठ व्यक्तायां वाची वर्तते। तो व्यक्त वचनस्य विषयः काव्यं भवति, तर्हि वागीन्द्रियस्य विषयस्तु शब्द विशेषः एव भवति, शब्दः एव भवति, न तु अर्थः। अर्थो हि वागीन्द्रियस्य विषयः नास्ति, अर्थस्य उच्चारणं न संभवति। तो काव्यम् उच्चैः पठ्यते इति व्यवहारेण सिद्ध्यति यत् काव्यपदस्य शक्तिः शब्द विशेषे अस्ति। स शब्द विशेषः मया रसगंगाधर कृता पूर्वम् उक्तः रमणीयार्थ प्रतिपादक शब्दः, चमत्कारवान शब्दः, चमत्कार जनक भावना विषयार्थ प्रतिपादकः शब्दः। तो शब्दः विशेष्य रूपेण वर्तते, तो शब्दे एव उच्चारण विषयता संभवति। किंतु अर्थः यः वर्तते तत्र अर्थांशे उच्चारण विषयता नास्ति। अपरः व्यवहारः भवति काव्यात् अर्थः अवगम्यते। काव्यात् अर्थस्य ज्ञानं भवति। तो काव्यात् इति पंचमी वर्तते। तो काव्यात् अर्थः ज्ञायते। तो पंचम्या प्रतिपाद्यते यत् काव्य पदार्थः अन्यः अस्ति।
अर्थ पदार्थ अन्यः वर्तते। यदि उच्यते अयम वृक्षात् पतितः, तब वृक्ष भिन्नः पदार्थः, यह पतति ततः स पतनकर्ता भिन्नः पदार्थः। तथैव काव्यात् इति पंचमी निर्देशेन ज्ञाप्यते यत् काव्य पदार्थ अन्यः वर्तते तस्मात् अर्थस्य ज्ञानं भवति। तत् काव्यम् अर्थज्ञानस्य कारणम् अस्ति, न तु अर्थः काव्यम्। अनेन व्यवहारेण अपि शब्द विशेषस्यैव काव्यत्वं सिद्ध्यति, यतो हि शब्द विशेषात् एव अर्थः अवगम्यते। एवं काव्यं श्रुतम् अर्थो न ज्ञातः। श्रवणं तु शब्दस्यैव भवति, व्यवहारः लोके भवति काव्यं श्रुतम्। तर्हि श्रुति ही वर्तते या यत् श्रवणेन्द्रियं वर्तते, श्रवणेन्द्रियस्य विषयता शब्दे एव संभवति, न तु अर्थे। तो श्रुतम श्रवण कर्मता, तो प्रत्ययस्य अर्थः कर्म वर्तते। तो श्रवण कर्मता श्रवण विषयता शब्दे एव संभवति। तो व्यवहारः भवति मया काव्यं श्रुतं किन्तु अर्थः न ज्ञातः, तस्य अर्थः मया न ज्ञातः। अनेनापि व्यवहारेण प्रतीयते शब्द काव्य पदार्थ भिन्नः शब्दरूपः अस्ति। अर्थः यः वर्तते स काव्य पदार्थः नास्ति। इत्यादि विश्वजनीन व्यवहारतः, इत्यादयः ये व्यवहाराः सन्ति ते विश्वजनीनाः सन्ति। विश्वेभ्यः जनेभ्यः या विश्वेषु जनेषु प्रसिद्धाः सन्ति। सर्वे जनाः एवं व्यवहारं कुर्वन्ति। अतः इत्यादयः ये विश्वजनीनाः सार्वजनीनाः सर्वेषु जनेषु प्रसिद्धाः ये सन्ति व्यवहाराः, तेभ्यः व्यवहारेभ्यः व्यवहारतः। अनेन व्यवहारेण शब्द विशेषः एव काव्यपदस्य अर्थः सिद्ध्यति। त इत्यादि विश्वजनीनाः इत्यादयः विश्वजनीनाः यः व्यवहाराः तेभ्यः विश्वजनीन व्यवहारतः प्रत्युत तद्वैपरीत्येन, प्रत्युत इति अव्ययम् पूर्व प्रतिपादितात् वैपरीत्यं सूचयति। प्राचीनस्तु शब्दार्थौ शब्दार्थयुगलम् काव्य पदार्थः उक्तम्, किन्तु तद वैपरीत्येन अनेन व्यवहार रूपेण विश्वजनीन व्यवहार रूपेण प्रमाणेन शब्द विशेषस्य एव काव्य पदार्थत्व प्रतिपत्तेश्च। काव्य पदस्य यः अर्थः वर्तते तद्गतम् अर्थत्वं काव्य पदार्थत्वस्य प्रतिपत्तिः ज्ञानम् शब्द विशेषस्यैव भवति, अर्थात शब्द विशेषेव प्रतीयते यत् काव्य पदार्थत्वम् अस्ति।
शब्द विशेष निष्ठम एव काव्य पदार्थत्वं वर्तते। काव्य शब्दस्य पद अर्थः शब्द विशेषः एव अस्ति। तो काव्य पदार्थत्वस्य प्रतिपत्तेः ज्ञानात् च इत्यनेन शब्दार्थ युगलस्य काव्य शब्दवाच्यत्वे मानाभावः सूचितः वर्तते। तो च शब्देन कः अर्थः समुच्चीयते? काव्य शब्दस्य शब्दार्थ युगल रूपः अर्थः अस्ति इत्यत्र प्रमाणाभावः इति एको हेतु। प्रमाणं नास्ति, तस्मात् कारणात् काव्य शब्दस्य अर्थः शब्दार्थ युगलं न मंतव्यम्। द्वितीय हेतु वर्तते कि व्यवहार रूपं प्रमाणं वर्तते। व्यवहार विरोधः स्यात् यदि शब्दार्थ युगलस्य काव्य पदार्थता उच्यते। तो च शब्देन कारणद्वयं प्रतिपादितम्। काव्य शब्दार्थ शब्दार्थ युगलं नास्ति, अपितु शब्द विशेषः अस्ति। शब्दे विशेषः वर्तते रमणीयार्थ प्रतिपादकत्वम्। चमत्कार जनक भावना विषयार्थ प्रतिपादकत्वं यस्मिन् शब्दे भवति स एव शब्द विशेषः काव्यं वर्तते। अत्र पुनः पूर्वपक्षः भवति यः प्राचीनानां पक्षं ग्रहीष्यति स वक्तुं शक्नोति नहि भोः पंडितराज, काव्य शब्दस्य अर्थस्तु शब्दार्थ युगलम एव वर्तते। काव्य शब्दस्य संकेतितः अर्थः शब्दार्थ युगलम अस्ति, तो मुख्यार्थः च वर्तते। किंतु भवान् लक्षणां जानाति यत्र मुख्यार्थः बाधितः भवति तत्र लक्षणया मुख्यार्थ संबद्धः अन्यः अर्थः गृह्यते। तो एवं काव्य शब्दस्य मुख्यार्थः वर्तते शब्दार्थ युगलम्, किंतु काव्यम उच्चैः पठ्यते। अत्र शब्दार्थ युगलस्य पठनं न संभवति, शब्दमात्रस्य पठनं संभवति। अतः अत्र काव्य शब्दस्य शब्दार्थ युगल रूपः यः अर्थः वर्तते तस्मिन् शब्दार्थ युगल रूपे अर्थे पठन कर्मत्वं बाधितं वर्तते। अतः मुख्यार्थ बाधात् लक्षणा स्वीकरणीया। तर्हि लक्षणया अर्थः यत्र केवलः शब्दः कर्तव्यः। एवं काव्यं श्रुतम् इत्यत्रापि काव्य शब्दस्य लक्ष्यार्थः ग्राह्यः, अर्थात् शब्द रूपः अंशः यः वर्तते काव्यस्य स श्रुतः। अत्र काव्य शब्दस्य मुख्यार्थः शब्दार्थौ शब्दार्थ युगलम्, तस्य एकदेशः शब्द रूपः एकदेशः अत्र पठन क्रियया श्रवण क्रियया अन्वेति। अतः लक्षणया अत्र उपपत्तिः स्वीकरणीया।
अन्यत्रापि दृश्यते ये शब्दाः समूहवाचकाः भवन्ति तेषां समूहरूपः अर्थः यत्र बाधितः भवति तत्र अवयवे लक्षणा स्वीक्रियते। यथा कस्य पटस्य एक देशः दग्धः, कस्य चित् वस्त्रम् अस्ति तस्य एक देशः अवयवः दग्धः, किन्तु व्यवहारः भवति पटः दग्धः। तो पटः दग्धः तो पट रूपेण तो अवयवी संपूर्णः उच्यते मुख्यार्थः। तो दहन क्रियया दहन कर्मतायाः संबंधः संपूर्णे पटे नास्ति, पटस्य एक देशे वर्तते। अतः तत्र पट शब्दस्य लक्षणया अर्थः क्रियते पटस्य एक देशः दग्धः। तो पट शब्दः लक्षणया स्वार्थैक देशम् अवयवं बोधयति। पट शब्दस्य मुख्यार्थः अवयवी वर्तते, लक्ष्यार्थः अवयवः भवति। एवं मुख्यार्थ लक्ष्यार्थयोः अवयवावयवी भावः संबंधः वर्तते। तो अवयवी रूपः पदार्थः यः वर्तते तस्य स्वावयवभूतेन अर्थेन संबंधः वर्तते। इत्थं पंचाल इति शब्दः समग्रस्य पंचालस्य बोधकः, किन्तु यदा पूर्वे पंचालाः उच्यते उत्तरे पंचालाः, तत्र पूर्वोत्तर शब्द सान्निध्येन पंचाल शब्दस्य समूह रूपः अर्थः अवयवी रूपः अर्थः बाधितः भवति। अतः तस्य एक देशे अवयवी लक्षणा स्वीक्रियते। तैल मिश्रितम् अन्नं भुक्तम्, घृत मिश्रितम् अन्नं भुक्तम् किन्तु उच्यते घृतं भुक्तम्। एवं लक्षणया अयं व्यवहारः उपपादनीयः, किन्तु यत्र मुख्यार्थबाधः नास्ति तत्र काव्य शब्दस्य मुख्यार्थः शब्दार्थ युगलम् एव वर्तते इति स्वीकरणीयम्। अतः पूर्व पक्षः अस्ति व्यवहारः शब्दमात्रे, शब्दमात्र विषयकः व्यवहारः काव्यपदनिष्ठया लक्षणया उपपादनीयः साधनीयः इति चेत् यदि एवं प्राचीनमत समर्थकैः उच्यते तदा कथयति स्यादपि एवं कथनं स्यात् संभवेत्। कदा संभवेत् तर्हि अग्रे प्रतिपाद्यते। यदि काव्य शब्दस्य शब्दार्थ युगले शक्तिः अस्ति, काव्य शब्दस्य शब्दार्थ युगलम् अर्थः अस्ति इत्यत्र किमपि प्रमाणं स्यात्। यत्र तु प्रमाणं वर्तते कि पट शब्दः अवयवी विशेष बोधकः वर्तते, पंचाल शब्दः समग्र देश विशेषस्य बोधकः वर्तते इति सार्वजनीना प्रसिद्धिः अस्ति। तर्हि तत्र यदि मुख्यार्थबाधः भवति तदा लक्षणा आश्रियते। किन्तु काव्य शब्दस्य मुख्यार्थः वर्तते शब्दार्थ युगलम्
इति यावत् न निर्णीयते तावत् लक्षणा कथम आश्रयितुं शक्यते। काव्यपदस्य शब्दार्थ जुगले शक्ति अस्ति इत्यत्र यदि किंचन प्रमाणं स्यात् तदा तु काव्य शब्दस्य मुख्यार्थ शब्दार्थ जुगलं स्वीकर्तुं शक्येत। और एतादृशे स्थले तु लक्षणा स्वीकरणीया स्यात्, किन्तु तथा नास्ति। इति चेत् स्यादपि एवं यदि काव्य पदार्थतया पराभिमते शब्दार्थ जुगले परैः परशब्देन प्राचीनाः मम्मटादयः ग्राह्याः, तो प्राचीनैः मम्मटादिभिः अभिमतं स्वीकृतं यत् वर्तते शब्दार्थ जुगलम्। कथं स्वीकृतं वर्तते, तो काव्य पदार्थतया, काव्यस्य पदार्थत्वेन परे प्राचीनाः शब्दार्थ जुगलं स्वीकृतवन्तः। प्राचीनानां मते काव्य पदार्थ शब्दार्थ युगलम्। तो तस्मिन् काव्य पदार्थतया परैः अभिमते शब्दार्थ युगले काव्य शब्द शक्तेः कि तस्मिन् शब्दार्थ युगले काव्य शब्दस्य शक्तिः वर्तते, व्यंजना संबंधाय अस्ति, अभिधा वर्तते इति काव्य शब्द शक्तेः प्रमापकम् बोधकम् प्रमाणेन बोधकम् प्रमापकम् प्रमायाः जनकम् यथार्थानुभवस्य जनकम् दृढ़तरं किमपि प्रमाणं स्यात्। तदेव तु न पश्यामः, किन्तु तदेव प्रमाणं तु वयं न पश्यामः। यदि प्रमायाः जनकं प्रमापकं किमपि दृढ़तरं प्रमाणं स्यात् यत् प्रमाणं साधयेत् यत् काव्य शब्दस्य शब्दार्थ युगले शक्तिः अस्ति, तदा तु एवं वक्तुं शक्यते लक्षणया व्यवहारोपपादनीयः इति एवं स्यात्, एवं संभवेत्, किन्तु नास्ति। तदेव तु न पश्यामः। काव्य शब्दस्य शब्दार्थ युगले शक्ति वर्तते इति वयं न पश्यामः। तर्हि पुनः प्राचीन सिद्धांतवादी वक्तुम् अर्हति यत् भामहादयः एते सर्वे प्राचीनाः जन्ते ये सन्ति ते आप्ताः सन्ति, त आप्तवाक्यम् अपि तु प्रमाणं भवति। आप्तः स पुरुषः भवति यः यथार्थ ज्ञानवान् भवति, यथार्थं जानाति, रागेन लोभेन च कदाचिदपि मिथ्या न वदति, स आप्तः पुरुषः उच्यते। तो एते मम्मटादयः आप्ताः सन्ति, एते वदन्ति यत् काव्य शब्दस्य शक्तिः शब्दार्थ युगले अस्ति, तददोषौ शब्दार्थौ सगुणावनलंकृति पुनः क्वापि स्वयं साक्षात् उक्तम्। त आप्तवाक्येन काव्य शब्दस्य शब्दार्थ युगले शक्तिग्रह सिद्धः, काव्य पदार्थः काव्य शब्दस्य मुख्यार्थः शब्दार्थ युगलं जातम्। किन्तु काव्यम् उच्चैः पठ्यते इत्यत्र मुख्यार्थः बाधितः, अतः लक्षणा
आश्रयणीया इति वक्तुं शक्नोति कश्चित् प्राचीनमतं समर्थयमानः कश्चित् एवं वक्तुं शक्नोति। यदि एवं वक्तुम् इच्छति कश्चित् तर्हि तेन न वक्तव्यम्। यतोहि प्राचीनानां मतम् एव अत्र खण्डनीयं वर्तते। ते विमताः सन्ति, मत्तः तेषां विरुद्धं मतं वर्तते। तो विरुद्धं मतं येषां वर्तते ते विमताः सन्ति। तो विमतानां वाक्यं श्रद्धेयं न भवति, श्रद्धायाः योग्यं न भवति, श्रद्धा पात्रं न भवति। अतः तेषाम् आप्तत्वे एव संदेहः वर्तते। अतः तत्प्रयुक्ते वाक्ये कथं श्रद्धा स्यात्। तो विमत वाक्यम, यह विरोधी वर्तते, तस्य वाक्यम तो प्रमाण रूपेण स्वीकर्तुं न शक्यते। अन्यथा तो विमतत्वम् एव तत्र न भवति, विरोधित्वम् एव तत्र न भवति। अतः विमत वाक्यम तो अश्रद्धेयम् एव। अतः मम्मटादीनां वाक्येन काव्य शब्दस्य शब्दार्थ युगले शक्ति ही निर्णेतुं न शक्यते। तो विमत वाक्यम तो अश्रद्धेयम् एव भवति। एवं निष्कर्षः प्रतिपाद्यते। इत्थं च असति काव्य शब्दस्य शब्दार्थ युगल शक्ति ग्राहके प्रमाणे। काव्य शब्दस्य शब्दार्थ युगले या वर्तते, शब्दार्थयोः या वर्तते शक्तिः, तस्य ग्राहके बोधके प्रमाणे असति अविद्यमाने काव्य शब्दस्य शब्दार्थ युगले शक्तेः ग्राहकं प्रमाणं नास्ति। किंतु शब्द विशेषे काव्य शब्दस्य शक्तिः अस्ति इत्यत्र प्रमाणं वर्तते व्यवहारः, विश्वजनीनः व्यवहारः। तो इत्थं च असति काव्य शब्दस्य शब्दार्थ युगल शक्ति ग्राहके प्रमाणे प्रागुक्त व्यवहारतः, प्राग पूर्वम उक्ताः ये व्यवहाराः तेभ्यः शब्द विशेषे काव्य शब्दस्य शक्तिः सिद्ध्यति। तो प्रागुक्त विश्वजनीन व्यवहारता काव्य विशेषे सिद्ध्यन्तिं शक्तिं को नाम निवारयितुम् इष्टे। कः इष्टे, कः समर्थः भवति, कश्चिदपि समर्थः नास्ति। पूर्वं ये व्यवहाराः उक्ताः तद् व्यवहार रूप प्रमाणेन काव्यपदस्य शक्तिः शब्द विशेषे एव सिद्ध्यति। अतः व्यवहार प्रमाण सिद्धां शब्द विशेषे काव्य पद शक्तिं कश्चिदपि निवारयितुं निषिद्धुं अवरोद्धुं न शक्नोति। तो कः इष्टे, कश्चिदपि न इष्टे। केचन वदन्ति स्म कि मम्मटादयः
केवलम शब्दम केवलम अर्थम वा काव्य पदार्थम न उक्तवन्तः अपितु शब्दार्थो इति उक्तवन्तः। तेषां समीपे काचन एका युक्तिः न आसीत् कि शब्दः एव काव्यत्वेन स्वीकरणीयः अथवा अर्थः एव काव्यत्वेन स्वीकरणीयः इति काचित् एक पक्षस्य साधिका युक्तिः न आसीत्। यतएव तैः शब्दार्थो काव्यम इति उक्तम् इति केचन वदन्ति। क्वचित् शब्दे एव चमत्कृतिः विश्राम्यति, क्वचित् अर्थे, क्वचित् शब्दे अलङ्कारः भवति, क्वचित् अर्थे। तो चमत्कृति जनकत्वं शब्देपि वर्तते अर्थेपि वर्तते, अतः काचित् विनिगमना नास्ति। विनिगमना शब्दस्य अर्थः भवति एकतर पक्ष साधनी या एकतर पक्षपातिनी युक्ति, सा युक्ति तत्प्रमाणम येन प्रमाणेन एकः पक्षः साध्यते। कि काव्य शब्दस्य अर्थः शब्दः स्वीकरणीयः अथवा अर्थः स्वीकरणीयः इति द्वौ पक्षौ स्तः। तत्र प्राचीनानां समीपे किंचित एकं प्रमाणं न आसीत् येन ते निर्णयम् अकरिष्यन् यत् शब्दः एव काव्यं भवति अथवा अर्थः एव। तो एक पक्षस्य साधिका युक्तिः न आसीत्, ततः तैः शब्दार्थयोः काव्यत्वम् उक्तम् कि शब्दार्थो काव्यम्। इत्थं एतेन अनेन विनिगमना बिरहात् विनिगमनायाः शब्दार्थयोः शब्दस्य अर्थस्य वा काव्यत्व साधिकायाः युक्तेः प्रमाणस्य अभावात् उभयत्र शक्तिः अस्ति। काव्य शब्दस्य शक्तिः उभयस्मिन् वर्तते, शब्दार्थ युगले वर्तते। इति यत् केनचित् उक्तं तत् प्रत्युक्तं भवति, तत् खंडितं भवति, प्रत्युक्तं निराकृतं भवति। शब्दः काव्यम् अथवा अर्थः काव्यम् इत्यत्र तैः विनिगमना न अधिगता, किंतु विनिगमना अस्ति, व्यवहारः एव वर्तते। काव्यं श्रुतं, काव्यं पठ्यते, काव्यात् अर्थोऽवगम्यते इति जे व्यवहाराः सन्ति ते एकमेव पक्षं सूचयन्ति यत् काव्यशब्दस्य अर्थः शब्दविशेषः एव वर्तते। अतः व्यवहाररूपा विनिगमना अत्र अस्ति। व्यवहारः एकं पक्षं साधयति, अतः ये विनिगमनायाः अभावं स्वीकुर्वन्ति स्म ते प्रत्युक्ताः, तेषां मतं खण्डितम्। एतेन विनिगमनायाः अभावात् उभयत्र शब्दार्थ युगले शक्ति अस्ति इति प्रत्युक्तं खण्डितम्। एवं प्रकारेण पंडितराजः प्राचीनान् उपदिशति कि इत्थं व्यवहार विशेषेण शब्द विशेषस्यैव काव्य पदार्थत्वं सिद्ध्यति। अतः व्यवहार बलात्
यह काव्य पदार्थः सिद्धः तस्यैव लक्षणं करणीयं वर्तते न तु स्वकल्पितस्य काव्य पदार्थस्य लक्षणं करणीयम्। लक्षणं तस्य क्रियते यः प्रसिद्धः पदार्थः भवति, पृथ्वी सर्वैः अनुभूयते, अतः प्रसिद्धः अस्ति, अतः तस्याः लक्षणं क्रियते। तथैव काव्यशब्दस्य अर्थः शब्दविशेषः प्रसिद्धः वर्तते एतैः व्यवहारैः। अतः प्रसिद्धः यः काव्य पदार्थः वर्तते तस्यैव लक्षणं कर्तव्यं कि काव्य पदार्थः कः। तो शब्द विशेषः एव काव्य पदार्थः, तर्हि कः शब्द विशेषः का काव्य पदार्थः इति लक्षणं करणीयम्। तत् एवं शब्द विशेषस्यैव तस्मात् एवं शब्द विशेषस्यैव काव्य पदार्थत्वे सिद्धे सति तस्य एव लक्षणं वक्तुं युक्तम् अस्ति, न तु स्वकल्पितस्य काव्य पदार्थस्य। तो स्वकल्पितस्य काव्य पदार्थस्य लक्षणं न वक्तव्यं न वाच्यं कि मदीयं काव्यम एतद् वर्तते, काव्य शब्दस्य अयम् अर्थः वर्तते। यदि कश्चित् लक्षणं कुर्यात्, अहं खड्गस्य लक्षणं करोमि, तर्हि स कुर्यात् कि यः तन्तुभिः निष्पद्यते, यः धार्यते, यः अंगानि च आच्छादयति, स पदार्थः खड्गः वर्तते। तर्हि एतादृशः खड्ग पदार्थः प्रसिद्धः नास्ति। खड्ग शब्दस्य अर्थः एतादृशः न प्रसिद्धः, अपि तु स तु पट पदार्थस्य अर्थः प्रसिद्धः वर्तते। एवं काव्य शब्दस्य स्वयमेव नूतनम् अर्थं कल्पयित्वा तथा लक्षणकरणं युक्तं नास्ति। तो न तु स्वकल्पितस्य काव्य पदार्थस्य। एषैव च वेद पुराणादि लक्षणेषु अपि गतिः। वेद शब्दः कः वर्तते? तो अर्थ विशेष प्रतिपादकः वेदः। अर्थ विशेष प्रतिपादकं पुराणम। तो अर्थ विशेषस्य बोधकः यः शब्दः वर्तते स शब्दः एव काव्य वेदः उच्यते। अतएव कश्चित् यदि वेदस्य अर्थम् अनुवादं दृष्ट्वा पठति जानाति तदा स वेदाध्यायी न उच्यते। शब्दः यदा उच्चार्यते, शब्दः यदा अधीयते तो तदेव वेदाध्ययनं स्वाध्यायोध्येतव्यः। तो शब्दोच्चारणं तत्र गुरुमुखात् अभिप्रेतं वर्तते। तो अर्थ विशेष प्रतिपादकः शब्द विशेषः वेदः, अर्थ विशेष प्रतिपादकः शब्द विशेषः पुराणम्। तो वेद पुराणादि लक्षणेषु एषा एव गतिः। तो शब्द विशेषे एव वेदत्वं वर्तते, शब्द विशेषे एव पुराणत्वं वर्तते, न तो शब्दार्थयोः पुराणत्वं। वेद शब्दस्य अर्थः शब्दार्थ युगल विशेषः नास्ति। पुराण शब्दस्य अर्थः शब्दार्थो न स्तः, शब्दार्थ युगलं नास्ति इति। अन्यथा तत्रापि इयं दुरवस्था स्यात्। एषा दुरवस्था दुर्व्यवस्था तत्रापि स्यात्। तत्रापि व्यवहारः भवति। वेदः पठ्यते, वेदात् अर्थः अवगम्यते, पुराणं पठ्यते, पुराणात् अर्थः अवगम्यते। पुराणं मया श्रुतं, समग्रं भागवत पुराणं श्रुतं, अर्थः न ज्ञातः। पुराणम् उच्चैः पठितं। तो अत्र वेद पुराणादि शब्दस्यापि शब्द विशेषे एव अर्थः वर्तते। अन्यथा यदि शब्दार्थ
विशेषौ वेदः पुराणम् इति उच्यते तर्हि सा दुरवस्था उक्तानां व्यवहाराणाम् अनुपपत्तिः या वर्तते सा एव दुरवस्था अस्ति।